ऋतं वदिष्यामि ब्रह्मामवतु अवतु माम् ॐ शान्तिः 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 ॐ अथ पुरुषो ह वै नारायण कामयत प्रजा सृजेयेति मनः सर्वेन्द्रियाणि च कं वायुर्ज्योतिरापपृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणाद्रिन्द्रो जायते नारायणाद्वादशादित्यरुद्राववः सर्वानश्चन्दांसि नारायणात् प्रवर्तन्ते एतद्ऋग्वेदशिरो योधीते ब्रह्मा नारायणः शक्रश्च नारायणः दिशश्च नारायणः ऊर्ध्वस्थ नारायणः अन्तर्बहिश्च नारायणः यद्भूतं यच्च भव्यम् न द्वितीयो अस्ति कश्चिद् य एवं वेद स विष्णुरेव भवति स विष्णुरेव भवति एतत् यजुर्वेदशिरो योधीते त्वामित्यग्रे व्याहरेत् नारायणायेत्युपरिष्टा नमैति द्वे अक्षरे एतत्